ओम श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री गुरुभ्यो नमः। ओम श्री नमो भगवते वासुदेवाय। श्री हरि वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं। श्रीकृष्णौ वन्दे जगद्गुरुम्। यं ब्रह्मा वरुणेन्द्ररुद्रम शान्ताकारं भुजगक्षयणं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्त्वये वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तन्न विदुःसुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। श्री गणेशाय नमः। ओम श्री गणेशाय नमः। ओम श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतै लोके किं वाप्येकं परायणं स्तुवन्तः कं कमरचन्तः प्राप्नुयुर्माणवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्मवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्वनाम सहस्रेण पुरुषः सततस्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन्स्तुवन्नमस्यांश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञै लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्त्वयैरेच्छन्नरः सदा। परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानाय च मङ्गलं दैवतं दैवतानाय च भूतानां यो व्ययाप्तिता यतः सर्वाणि भूतानि भवत्यागि युगगमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रदानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानः पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्ताणुर्भूतादिर्निधिरव्ययः सम्भो
पावनो भर्ता प्रभुरेश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महस्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोमरः प्रभु विश्वकर्मा मनुस्त्वष्टः स्तविरो ध्रुवः अग्राह्यः शाश्वत कृष्णो लोहिताक्षप्रतर्दनः प्रभुतस्त्रिकुब्धाम पवित्रं मङ्गलं परम् ईशान्य प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अणुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वादिरुच्यतः वृषा कपिरमेयात्मा सर्वयोगविनश्रुतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्तानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्वीक्षसेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्विभश्चतुर्द्रष्टचतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अणघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्राशुरमोघः शुचिरुचिता अतीन्द्रः सर्वगः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो मुहस्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्दर्शवपुः श्रीमान् अमेयात्मा महातिदृक् महेश्वासो महिर्भर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविताम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगौतमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदुःखसिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मशनः शास्त्रा विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्पर्धि वाचस्पतिरुदारधीः अग्निर्ग्रामणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रसाक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः अहः संवर्तको वह्निरनिलोधरणित्तरः सुप्रसादः प्रसन्नात्मा विश्वभुक् विभुः सत्कर्ता सत्कृतिः साधुर्जन्धुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकुच्छुचि सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः ऋषा हि ऋषभो विष्णुर्ऋषपर्वा ऋषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाश आत्मा प्रतापणः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृताशुद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधे जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभु युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यव्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषोरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धधरो धूर्यो वरुदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तावरस्तारुः शूरिः अनुकूलः शतावर्तः पद्मपद्मिनिवेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरवृत् महद्धिरुद्धात्मा मोक्षो गरुडध्वजः अतुलः शरभो भीमो समयज्ञो
हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितेञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गृहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परद्धिः परमत्पष्ट तुष्ट पुष्ट क्षुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयाः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रवणः पृथुः हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनः कालः परमेष्टिः परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञो युज्यो महेश्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सि रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविदात्मा सहस्राशुर्विधाता कृतलक्षणः गभस्तनेमि सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुचित् पुरुसप्तमः विनयो जय सत्यसन्धो दाश्राः सात्वतां पति जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भो निधरनन्तात्मा महोदतिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रबोधनः आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दस् सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः साङ्गोजितः कृष्णो दृढः सङ्घर्षणोच्युतः वरुणो वारुणो रुक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यज्योतिरादित्यः सहिष्णुर्गतिसप्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवि सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिसामासामगस्साम निर्वाणं भेषजं विशक् संन्यासपुच्छमशान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुमलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकुच्छिवः श्रीवत्सवक्षा श्रीनिवास श्रीपति श्रीमतांबरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमल्लोकत्रयश्चयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सकीर्तिच्छिन्न संशयः उद्दीर्णः सर्वदिक्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मान्नर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमी निहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेवः
कामपालक कामिकान्तः कृतागमः अनिर्दर्शव पुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्राह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा मुहुरगः महाकर्तुर्महायज्वा महायज्ञो महाहवि स्तव्यस्तव्यप्रियस्तोत्रं स्तुतिस्तोतारणप्रिया पूर्णः पुर्यत् स्तुतिस्तोतारणप्रियाः पूर्णः पुर्यता पुण्यः पुण्यकीर्तिरनामयाः मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनाहवि सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैको सबक्कः किं यत्तत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशीलशलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा वेदजो धन्यः सत्यमेधाधराधरः तेजो रुषो दुतिधरः सर्वशस्त्रभूताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गति चतुरात्मा चतुर्वेदविवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरितविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभो सुलोचनः अर्को वासनशृङ्गी जयन्ती सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नलः अमृतांश्मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुरतः सिद्धः शत्रुतापनः न्यक्रोधो दुम्बरो शत्वः चाणुरान्ध्रनिषूदनः सहस्राज सप्तजिह्वः सप्तैधः सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अनुद्बृहः कुशस्थूलो गुन्धृन्निर्गुणो महान् अधृतस्वधृतस्वाक्षः प्राग्वंशो वंशवर्धनः भारभूत्कथितो योगी योगिशः सर्वकामदः अश्रमश्रमणः श्यामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयतादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सद्गतिज्योतिर्शुचिरुत्हुतुभुक् विभुः रविविरोचनः सूर्यः सविता रविलोचनः अनन्तो हूतभुक्भोक्ता सुखदो नैकजोऽग्रजः अनर्विन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति स्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरद्रः कुण्डली चक्री विक्रम्युर्जितशासनः शब्दातिकः शब्दसहः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृता पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः
अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जलजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजाग्रः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रवणः प्रमाणं प्राणनिलय प्राण प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिकः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञि यज्ञभुक् यज्ञसाधनः यज्ञात् कृद्गुह्य मन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिजः पापनाशनः शङ्खवृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः शङ्खवृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः